श्रीवेङ्कटेश्वर अष्टोत्तरशतनामस्तोत्रम् श्रीनिवासो श्री लक्ष्मीपतिरनामयः अमृतांशो जगद्वन्द्यो गोविन्द शाश्वतः प्रभुः शेषाद्रिनिलयो देव केशवो मधुसूदनः अमृतो माधव कृष्ण श्रीहरिज्ञानपञ्जरः श्रीवत्सवक्ष सर्वेषु गोपालपुरुषोत्तमः गोपीश्वरः परञ्ज्योतिवैकुण्ठ पतिरव्ययः सुधातनुर्यादवेन्द्रो नित्ययौवनरूपवान् चतुर्वेदात्मको विष्णुरच्युत पद्मिनीप्रियः धरापतिसुरपतिर्निर्मलो देवपूजितः चतुर्भुजश्चक्रधर त्रिधा माको निरातङ्को निरञ्जनः निराभासो निचतृप्तो निर्गुणो निरुपद्रवः गदाधरसव्यपाणि नन्दकी शङ्खधारकः अनेकमूर्तिरव्यक्तः कटिहस्तो वरप्रदः అనేకాత్నబంధు నార్తల ప్రదార పద్మందిర దామోదరో జగత్పాల పాప ఘనో భక్త వత్స్రమ సి జటామపుటోి శంఖ మజ్జోళసన్మంధుం नील मेघ सियाल पत्रार्चना प्रिय जगद्यापी जगत्कर्ता जगसाक्षी जगत्पति चिंतीता प्रदो जिष्णु दशाहो दस रूप देवकी सौरी अयग्रीव जनादन कन्या श्रवण वनमाली पद्मनाभो मृगया सक्तमानसः मानसः अश्वारूढखड्गधारी धनार्जनसमुत्सुकः घनसारलसन्मज्य कस्तूरी तिलकोज्ज्वलः सच्चिदानन्दरूपश्च जगन् यज्ञरूपो यज्ञभोक्ता चिन्मय परमेश्वरः परमार्थ प्रद श्रीमान् श्रीमान दो दंड विक्रम परात्पर पर ब्रह्म श्री विभूर जगदीश्वर एवं श्री वेंकटेश नामनाष्टोत्तर शतम पटता शुण्वता भक्त सर्वाभीष्ट प्रदम शुभम श्री संयम्य पटे नि सर्वान्मानुयात అష్టోత్తర శతనామో సంపూర్ణం మరిన్ని వీడియోల కోసం మా ని సబ్స్క్రైబ్ చేసుకోండి ఈ వీడియో నచ్చితే లైక్ చేయండి సబ్స్క్రైబ్ చేయండి షేర్ చేయండి కామెంట్ చేయండి